नृसिंहकवचं वक्षे प्रह्लादेनोदितं पुरा सर्वारक्षाकरं पुण्यं सर्वोपद्रवनाशनम् सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितम् विव्रतास्यं त्रिनयनं शरदिन्दुसुमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितम् चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलाशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चन सङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिस्थ स्फुरन्माणिक्यदीप्तिभिः विराजित पदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठे नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भव सर्वगोपीस्तम्भवासः फालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहारिर्मुनिवर्यस्तु ते प्रियः नासां मे सिंहानासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहो रसनां मम वक्त्रं पात्विन्दुवदनः सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिं मे पातु नृहरि स्वनाभि ब्रह्मसंस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यां मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् ऊरो मनोभवः पातु जानुनी नररूपधृक् जङ्घे पातु धराभार हर्ता ये सौ नृकेसरी सुरराज्य प्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुम् महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्युर्मृत्युर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेन्नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदेव्यानां ग्रहाणां विनिवारणम्
मृत्तिकोरगसम्भूत विषापहरणं परं ब्रह्मा राक्षसयक्षाणां दूरोत्सारणकारणम् भूर्जे वा तालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वमेवाजयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशच्च सहस्राणि पठेच्छुद्धात्मना नृणाम् कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम् तिलकं विन्यसेद्यस्तु तस्याग्रह भयं हरे त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च प्राशयेत्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगाः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः किमत्र बहुलोकैः नृसिंहसदृशो भवे मनसा चिन्तितं यत्तु स तच्चाप्नोत्यसंशयम् नृसिंहकवचं वक्षे प्रह्लादेनोदितं पुरा सर्वारक्षाकरं पुण्यं सर्वोपद्रवनाशनम् सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितम् विव्रतास्यं त्रिनयनं शरदिन्दुसुमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलाशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चन सङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिस्थ स्फुरन्माणिक्यदीप्तिभिः विराजित पदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितम् स्वहृत्कमलसंवासं कृत्वा तु कवचं पठे नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भव सर्वगोपीस्तम्भवासः फालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहारिर्मुनिवर्यस्तु ते प्रियः नासां मे सिंहानासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहो रसनां मम वक्त्रं पात्विन्दुवदनः सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिं मे पातु नृहरि स्वनाभि ब्रह्मसंस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं
गुह्यां मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् ऊरो मनोभवः पातु जानुनी नररूपधृक् जङ्घे पातु धराभार हर्ता ये सौनृकेसरी सुरराज्य प्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षः पुरुषः पातु मे सर्वशस्तनुम् महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्युर्मृत्युर्नृकेसरी इदं नृसिंह कवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेन्नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदेव्यानां ग्रहाणां विनिवारणम् वृश्चिकोरगसम्भूत विशापहरणं परं ब्रह्मा राक्षसयक्षाणां दूरोत्सारणकारणम् भूर्जे वा तालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशच्च सहस्राणि पठेच्छुद्धात्मना नृणाम् कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम् तिलकं विन्यसेद्यस्तु तस्याग्रह भयं हरे त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च प्राशयेत्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगाः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः किमत्र बहुलोकैना नृसिंहसदृशो भवेत् मनसा चिन्तितं यत्तु स तच्चाप्नोत्यसंशयम् नृसिंहकवचं वक्षे प्रह्लादेनोदितं पुरा सर्वारक्षाकरं पुण्यं सर्वोपद्रवनाशनम् सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितम् विव्रतास्यं त्रिनयनं शरदिन्दुसुमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलाशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चन सङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिस्थ
स्फुरन्माणिक्यदीप्तिभिः विराजिता पदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितम् स्वहृत्कमलसंवासं कृत्वा तु कवचं पठे नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भव सर्वगोपीस्तम्भवासः फालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहारिर्मुनिवर्यस्तु ते प्रियः नासां मे सिंहानासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहो रसनां मम वक्त्रं पात्विन्दुवदनः सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिं मे पातु नृहरि स्वनाभि ब्रह्मसंस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यां मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् ऊरो मनोभवः पातु जानुनी नररूपधृक् जङ्घे पातु धराभार हर्ता ये सौनृकेसरी सुरराज्य प्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षः पुरुषः पातु मे सर्वशस्तनुम् महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्युर्मृत्युर्नृकेसरी इदं नृसिंह कवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेन्नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदेव्यानां ग्रहाणां विनिवारणम् वृश्चिकोरगसम्भूत विशापहरणं परं ब्रह्मा राक्षसयक्षाणां दूरोत्सारणकारणम् भूर्जे वा तालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति त्वात्रिंशच्च सहस्राणि पठेच्छुद्धात्मना नृणाम् कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते
अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम् तिलकं विन्यसेद्यस्तु तस्याग्रह भयं हरे त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च प्राशयेत्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगाः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः किमत्र बहुलोकैना नृसिंहसदृशो भवेत् मनसा चिन्तितं यत्तु स तच्चाप्नोत्यसंशयम् नृसिंहकवचं वक्षे प्रह्लादेनोदितं पुरा सर्वारक्षाकरं पुण्यं सर्वोपद्रवनाशनम् सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितम् विव्रतास्यं त्रिनयनं शरदिन्दुसुमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलाशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चन सङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिस्थ स्फुरन्माणिक्यदीप्तिभिः विराजित पदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितम् स्वहृत्कमलसंवासं कृत्वा तु कवचं पठे नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भव सर्वगोपीस्तम्भवासः फालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहारिर्मुनिवर्यस्तुति प्रियः नासां मे सिंहानासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहो रसनां मम वक्त्रं पात्विन्दुवदनः सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिं मे पातु नृहरि स्वनाभि ब्रह्मसंस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यां मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् ऊरो मनोभवः पातु जानुनी नररूपधृक् जङ्घे पातु धराभार हर्ता ये सौनृकेसरी सुरराज्य प्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षः पुरुषः पातु मे सर्वशस्तनुम् महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां
सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्युर्मृत्युर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेन्नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदेव्यानां ग्रहाणां विनिवारणम् वृश्चिकोरगसम्भूत विशापहरणं परं ब्रह्मा राक्षसयक्षाणां दूरोत्सारणकारणम् भूर्जे वा तालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति त्वात्रिंशच्च सहस्राणि पठेच्छुद्धात्मना नृणाम् कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम् तिलकं विन्यसेद्यस्तु तस्याग्रह भयं हरे त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च प्राशयेत्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगाः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः किमत्र बहुलोकैः नृसिंहसदृशो भवेत् मनसा चिन्तितं यत्तु स तच्चाप्नोत्यसंशयम् नृसिंहकवचं वक्षे प्रह्लादेनोदितं पुरा सर्वारक्षाकरं पुण्यं सर्वोपद्रवनाशनम् सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितम् विव्रतास्यं त्रिनयनं शरदिन्दुसुमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलाशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चन सङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिस्थ स्फुरन्माणिक्यदीप्तिभिः विराजित पदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितम् स्वहृत्कमलसंवासं कृत्वा तु कवचं पठे नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भव सर्वगोपीस्तम्भवासः फालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहारिर्मुनिवर्यस्तुति प्रियः नासां मे सिंहानासस्तु मुखं लक्ष्मीमुखप्रियः
सर्वविद्याधिपः पातु नृसिंहो रसनां मम। वक्त्रं पात्विन्दुवदनः सदा प्रह्लादवन्दितः। नृसिंहः पातु मे कण्ठं स्कन्धौ भूभरणान्तकृत्। दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ। करौ मे देववरदो नृसिंहः पातु सर्वतः। हृदयं योगिसाध्यश्च निवासं पातु मे हरिः। मध्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारणः। नाभिं मे पातु नृहरिः स्वनाभि ब्रह्मसंस्तुतः। ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं। गुह्यां मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक्। ऊरो मनोभवः पातु जानुनी नररूपधृक्। जङ्घे पातु धराभार हर्ता ये सौनृकेसरी। सुरराज्यप्रदः पातु पादौ मे नृहरीश्वरः। सहस्रशीर्षः पुरुषः पातु मे सर्वशस्तनुम्। महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः। महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ। पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः। नृसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः। ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः। संसारभयदः पातु मृत्युर्मृत्युर्नृकेसरी। इदं नृसिंह कवचं प्रह्लादमुखमण्डितं। भक्तिमान्यः पठेन्नित्यं सर्वपापैः प्रमुच्यते। पुत्रवान् धनवान् लोके दीर्घायुरुपजायते। यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम्। सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्षदेव्यानां ग्रहाणां विनिवारणम्। वृश्चिकोरगसम्भूत विशापहरणं परं। ब्रह्मा राक्षसयक्षाणां दूरोत्सारणकारणम्। भूर्जे वा तालपत्रे वा कवचं लिखितं शुभं। करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः। देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत्। एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः। सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति। द्वात्रिंशच्च सहस्राणि पठेच्छुद्धात्मना नृणाम्। कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते। अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम्। तिलकं विन्यसेद्यस्तु तस्याग्रह भयं हरे। त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च। प्राशयेत्यो नरो मन्त्रं नृसिंहध्यानमाचरेत्। तस्य रोगाः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः। किमत्र बहुलोकैना नृसिंहा सदृशो भवेत्। मनसा चिन्तितं यत्तु स तच्चाप्नोत्यसंशयम्।
नृसिंहकवचं वक्षे प्रह्लादेनोदितं पुरा सर्वारक्षाकरं पुण्यं सर्वोपद्रवनाशनम् सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितम् विव्रतास्यं त्रिनयनं शरदिन्दुसुमाप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलाशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिस्थ स्फुरन्माणिक्यदीप्तिभिः विराजित पदद्वन्द्व